ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंडः पंचदशोध्यायः भांडीरवने राधा कृष्णयोर विवाहः नव संगम प्रस्तावश्च श्री नारायण उवाच एकदा कृष्ण सहित नंद वृंदावनम ययो तत्रोपवन भांडीरे चारयामास गोधनम सरस्वस्वादुतोयम् च पाययामास तत्पपो उवास वृक्षमूले च बालं कृत्वा स्ववक्षसि एतस्मिन्नन्तरे कृष्ण मायामानुष विग्रहः चकार मायया कस्मान् मेघाच्चन्नं नभो मुने मेघावृतं नभो दृष्ट्वा श्यामलं काननान्तरम् झंझावातं महाशब्दं वज्रशब्दं च दारुणं वृष्टिधारामतिस्तूलां कंपमानांश्च पादपान् दृष्ट्वैवं पतितस्कन्धानन्दो भयमवापः कथं यास्यामि गोवत्सान् विहाय स्वाश्रमं बत गृहं यदि न यास्यामि भवेत् बालकस्य किम् एवं नन्दे प्रवदति रुरोद श्रीहरिस्तदा पयोभिया हरिश्चैव पितुकण्ठं दधारसः एतस्मिन्नन्तरे राधा जगाम कृष्णसन्निधिम् गमनं कुभनिराज हंस कञ्जन गञ्जनम् शरत्पार्वण चन्द्राभा मुष्टवक्त्र मनोहरा शरण्मध्यान्न पद्मानां शोभामोचन लोचना परेतस्तारका पक्ष्मा विचित्र कज्जलोज्ज्वला कगेन्द्र चञ्चुचारुश्री शंसानाशकनासिका तन्मध्यस्थलशोभार्हा स्थूलमुक्ता फलोज्ज्वला कबरीवेश संयुक्ता मालते माल्यवेष्टिता ग्रेष्म मध्यान्न मार्तंड प्रभामुष्टक कुंडला पक्वबिंब फलानां च श्रीमुष्टाधर युग्मका मुक्ता पंक्ते प्रभातैक दंत पंक्ति समुज्ज्वला ईषत् प्रफुल्ल कुन्दानां सुप्रभानाशखस्मिता ईषत् प्रफुल्ल कुन्दानां सुप्रभानाशखस्मिता कस्तूरीबिन्दु संयुक्त सिन्दूरबिन्दु भूषिता कपालं मल्लिकायुक्तं बिभ्रते श्रेयुतं सती सुचारो वर्तुलाकार कपोल पुलकान्विता मणिरत्नेन्द्रसाराणां हारोरस्तलभूषिता
सुचारो श्री फलयुग कठिन स्तन संगता पत्रावली श्रिया युक्ता दीप्ता सद्रत्न तेजसा सुचारो वर्तुलाकार मुदरम सुमनोहरम विचित्र त्रिवली युक्तम निम्न नाभिम च बिभ्रतीम सद्रत्न सार रचित मेकला जल भूषिता कामास्त्र सार भूभंग योगींद्र चित्त मोहिनी कठिन श्रोणि युगलम धरणी धर निंदितम स्थल पद्म प्रभामुष्ट चरणम दधति मुदा रत्नभूषण संयुक्तम यावक द्रव संयुतम मणीन्द्र शोभा सम्मुष्ट सालक्तक पुनर्भवम सद्रत्न सार रचित क्वणन मंजीर रंजितम रत्न कंकण केयोर चारु शंक विभूषिता रत्नांगुलीय निकर वह्नि शुद्धांशु कुज्वला चारु चंपक पुष्पाणां प्रभा मुष्टकलेवरा सहस्रदल संयुक्त क्रीड़ा कमाल मुज्वलम श्रीमुख श्री दर्शनार्थम बिभ्रति रत्न दर्पणम दृष्ट्वा ताम निर्जने नंद विस्मयं परमं ययो चंद्रकोटे प्रभामुष्टां भासयन्तीं दिशो दश ननामतां साश्रुनेत्रो भक्तिनम्रात्मकन्धरः जानामि त्वां गर्गमुखात् पद्माधिक प्रियां हरेः जानामि मम महाविष्णोः परं निर्गुणमच्युतम् तथापि मोहितोऽहं च मानवो विष्णुमायया गृहाण प्राणनाथं च गच्छ भद्रे यथा सुखम् पश्चादास्यसि मत्पुत्रं कृत्वा पूर्णमनोरथम् इत्युक्त्वा प्रददौ तस्यै रुदन्तं बालकं भिया जग्राह बालकं राधा जहास मधुरं सुखात् उवाच नन्दं सायत्नान्न प्रकाश्यं सहस्यकम् उवाच नन्दं सायत्नान्न प्रकाश्यं रहस्यकम् अहं दृष्टा त्वया नन्द कति जन्म फलोदयात् प्राज्ञस्त्वं गर्गवचनात् सर्वं जानासि कारणम् अकत्यमावयोर्गोप्यं चरितं गोकुले व्रज वरं वृणो व्रजेश त्वं यत्ते मनसि वञ्चितं ददामि लीलया तुभ्यं देवानामपि दुर्लभम् राधिका वचनं श्रुत्वा तामुवाच व्रजेश्वरः युवयोश्चरणे भक्तिं देहि नान्यत्र मे स्पृहा युवयो सन्निधो वासं दास्यसि त्वं सुदुर्लभम् आवाभ्यां देहि जगताम् अम्बिके परमेश्वरी श्रुत्वा नन्दस्य वचनम् उवाच परमेश्वरी
दास्यामि दास्यमतुलम् इदानीं भक्तिरस्तु ते अवयोश्चरणं भोजे युवयोश्च दिवानिशम् प्रफुल्ल हृदये शश्वत् स्मृतिरस्तु सुदुर्लभा माया युवां च प्रच्छन्नो न करिष्यति मद्वरात् गोलोके यस्यथान्ते च विहाय मानवीं तनुम् एवमुक्त्वा तु सानन्दं कृत्वा कृष्णं स्ववक्षसि दूरं निनाय श्रीकृष्णं बाहुभ्यां च यथेप्सितम् कृत्वा वक्षसि तं कामाच्छलेशं श्लेषं चुचुम्ब च उलकाङ्कित सर्वाङ्गो सस्मार रासमण्डलम् एतस्मिन्नन्तरे राधा माया सद्रत्नमण्डपम् ददर्श रत्न कलश शतेन च समन्वितम् नानाविचित्र चित्राढ्यं चित्रकानन शोभितम् सिन्दूराकारमणिभिः स्तम्भस्तङ्गैर्विराजितम् चन्दना गुरुकस्तूरे कुङ्कुमद्रवयुक्तया संयुक्तं मालतीमाला समूहपुष्पशय्यया नानाभोगसमायुक्तं दिव्यदर्पणसंयुतं मणीन्द्रमुक्ता माणिक्यमालाजालैर्विभूषितम् मणीन्द्रसाररचितकपाटेन समन्वितम् भूषितं भूषितैर्वस्त्रैः पताकानिकरैर्वरैः कुङ्कुमाकारमणिभिः सप्तसोपानसंयुतम् युक्तं षट्पदसंयुक्तैः पुष्पोद्यानं च पुष्पितैः सा देवी मण्डपं दृष्ट्वा जगामाभ्यन्तरं मुदा ददर्श तत्र तम्बूलं कर्पूरादिसमन्वितं जलं च रत्नकुम्भस्थं स्वच्छं शीतं मनोहरम् सुधामधुभ्यां पूर्णानि रत्नकुम्भाणि नारद पुरुषं कमनीयं च किशोरश्यामसुन्दरम् कोटिकन्दर्पलीलाभं चन्दनेन विभूषितम् शयानं पुष्पशय्यायां सस्मितं सुमनोहरम् पीतवस्त्रपरिधानं प्रसन्नवदनिक्षणं मणीन्द्रसारनिर्माणं क्वणन्मञ्जीररञ्जितम् सद्रत्नसारनिर्माणकेयूरवलयान्वितम् मणीन्द्रकुण्डलाभ्यां च गण्डस्थलविराजितम् कौस्तुभेन मणीन्द्रेण वक्षस्थलसमुज्ज्वलम् शरत्पार्वणचन्द्रस्य प्रभामुष्टमुखोज्ज्वलम् शरत्प्रफुल्लकमलप्रभामोचनलोचनम् मालतीमाल्यसंश्लिष्ट शिखेपेच्च सुशोभितम् त्रिवं कचूडां बिभ्रन्तं पश्यन्तं रत्नमन्दिरम् क्रोडं बालकशून्यं च दृष्ट्वा तं नवयौवनम्
सर्वस्मृते स्वरूपासा तथापि विस्मयं ययो रूपं रासेश्वरी दृष्ट्वा मुमोह सुमनोहरम्। कामाच्चक्षुश्चकोराभ्यां मुखचन्द्रं पपमुदा निमेषरहिता राधा नवसङ्गमललसा पुलकाङ्कितसर्वाङ्गी सस्मिता मदनातुरा। सामुवाच हरिस्तत्र स्नेहानन सरोरुहाम् नवसङ्गमयोग्यं च पश्यन्तीं वक्रचक्षुषा। श्रीकृष्ण उवाच राधे स्मरसि गोलोक वृत्तान्तं सुरसंसदि अद्य पूर्णं करिष्यामि स्वीकृतं यत्पुरा प्रिये। त्वं मे प्राणाधिकाराधे प्रेयसी च वरानने यथा त्वं च तथाहं च भेदो हि नावयोर्ध्रुवं यथा क्षीरे च धवल्यं यथाग्नौ दाहिका सती यथा पृथिव्यां गन्धश्च तथाहं त्वयि सन्ततम्। विना मृदा घटं कर्तुं विना स्वर्णेन कुण्डलम् कुलालस्वर्णकारश्च न हि शक्त कदाचन तथा त्वया विना सृष्टिमहं कर्तुं न चक्षमः। सृष्टेराधारभूता त्वं बीजरूपोऽहमच्युतः आगच्छ शयने साध्वी कुरु वक्षस्थले हि माम्। त्वं मे शोभास्वरूपासि देहस्य भूषणं यथा कृष्णं वदान्त मां लोकास्त्वयैव रहितं यदा। श्रीकृष्णं च तदा तेऽपि त्वयैव सहितं परम् त्वं च श्रीस्त्वं च सम्पत्तेस्त्वमाधारस्वरूपिणी सर्वशक्ति स्वरूपासि सर्वरूपोऽहमक्षरः। यदा तेजस्वरूपोऽहं तेजोरूपासि त्वं सदा न शरीरे यदाहं च तदा त्वमशरीरिणी सर्वबीजस्वरूपोऽहं सदा योगेन सुन्दरी। त्वं च शक्ति स्वरूपा च सर्वस्त्रीरूपधारिणी ममाङ्गांशस्वरूपा त्वं मूलप्रकृतिरीश्वरी। शक्त्या बुद्ध्या च ज्ञानेन मया तुल्या वराणने आवयोर्भेदबुद्धिं च यः करोति नराधमः तस्य वासकालसूत्रे यावच्चन्द्रदिवकरो पूर्वान् सप्त परान् सप्त पुरुषान् पातयत् यदः। कोटिजन्मार्जितं पुण्यं तस्य नश्यति निश्चितम् अज्ञानादावयोर्निन्दां ये कुर्वन्ति नराधमाः। पच्यन्ते नरके घोरे यावच्चन्द्रदिवकरो राशब्दं कुर्वतस्त्रस्तो ददामि भक्तिमुत्तमाम्। धाशब्दं कुर्वत पश्चात्यामिश्रवणलोभतः ये सेवन्ते च दत्त्वा
मामुपचारांश्च षोडश यावजीवन पर्यन्तं या प्रीतिर्जायते मम सा प्रीतिर्मम जायेत अधा शब्दः ततोऽधिका प्रियान मे तथा राधेर्हदा वक्ता ततोऽधिकः ब्रह्मनानन्त शिवो धर्मो नर नारायणवृषि कपिलश्च गणेशश्च कार्तिकेयश्च मत्प्रियः लक्ष्मी सरस्वती दुर्गा सावित्री प्रकृतिस्तथा मम प्रियाश्च देवाश्च तास्तथापि न तत्समाः ते सर्वे प्राणतुल्या मे त्वं मे प्राणाधिका सती भिन्नस्थानस्थितास्ते च त्वं च वक्षस्थले स्थिता या मे चतुर्भुजा मूर्तेर् बिभर्ति वक्षसि प्रियां सोऽहं कृष्णस्वरूपस्त्वां विवाहामि स्वयं सदा इत्येवमुक्त्वा श्रीकृष्णस्तस्तौ तल्पे मनोरमे उवाच राधिकानाथं भक्तिनम्रात्मकन्धरा राधिकोवाच स्मरामि सर्वं जानामि विस्मरामि कथं विभो यत्त्वं वदसि सर्वाहं त्वत्पादाब्ज प्रसादतः ईश्वरस्या प्रिया केचित् प्रियाश्च कुत्र केचन ये यथा मां न स्मरन्ति तथा तेषु तव कृपा तृणं च पर्वतं कर्तु समर्थ पर्वतं तृणं तथापि योग्या योग्ये च सम्पत्तौ च समकृपा तिष्ठत्यहं शयानस्त्वं कथाभिर्यत्क्षणं गतं तत्क्षणं च युगसमम् नाहं प्रापयितुं क्षमा वक्षस्थले च शिरसि देहि ते चरणाम्बुजम् दुनोति मन्मनः सद्य त्वदीयविरहानलात् पुरपपात मे दृष्टे त्वदीयचरणाम्बुजे नेता मया न हि क्लेशात् द्रष्टो मन्यत् कलेवरम् प्रत्येकमङ्गं दृष्ट्वैव तत्ता शान्ते मुखाम्बुजे दृष्ट्वा मुखारविन्दं च नान्यं गन्तुं च साक्षमा राधिका वचनं श्रुत्वा जहास पुरुषोत्तमः तामुवाच हितं सत्यं श्रुते स्मृते निरूपितम् श्रीकृष्ण उवाच न खण्डनीयं तत्तत्र मया पूर्वं निरूपितम् तिष्ठभद्रे क्षणं भद्रं करिष्यामि तव प्रिये त्वन्मनोरथपूर्णस्य स्वयं कालः समागतः यस्य यल्लिखितं पूर्वं यत्र काले निरूपितं तदेव खण्डितुं राधे क्षमो नाहं च को विधिः विधातुश्च विधाताहं येषां यल्लेखनं कृतम्
ब्रह्मादीनां च क्षुद्राणां न तत्खण्ड्यं कदाचन एतस्मिन्नन्तरे ब्रह्मा जगाम पुरतो हरेः मालाकमण्डलुकर एषस्मेरच्चतुर्मुखः गत्वा ननामतं कृष्णं प्रतिष्ठाव यथागमम् साश्रुनेत्र पुलकितो भक्तिनम्रात्मकन्दरः स्तुत्वा नत्वा जगद्धाता जगाम हरिसन्निधिम् पुनर्नत्वा प्रभुं भक्त्या जगामार्हधिकान्तिकम् मूर्ध्नाननाम भक्त्या च मातुस्तच्चरणाम्बुजे चकार सम्भ्रमेणैव जटजालेन वेष्टितम् कमण्डलो जलेनैव शीघ्रं प्रक्षालितं मुदा यथा गमं प्रतिष्ठाव पुष्पाञ्जलियुतः पुनः ब्रह्मोवाच हे मातस्त्वत्पदाम्बोजं द्रष्टुं कृष्णप्रसादतः सुदुर्लभं च सर्वेषां भारते च विशेषतः षष्टिवर्षसहस्राणि तपस्तप्तं पुरा मया भास्करे पुष्करे तीर्थे कृष्णस्य परमात्मनः आजगाम वरं दातुं वरदाता हरि स्वयं वरं वृणीष्वेत्युक्ते च स्वाभीष्टं च वृतं मुदा अधिकचरणां भोजं सर्वेषामपि दुर्लभम् हे गुणातीतमे शीघ्रम् अधुनैव प्रदर्शय मयेत्युक्तो हरिरयम् उवाच मां तपस्विनम् दर्शयिष्यामि काले च वत्सेदानीं शमिति च नहीश्वराज्ञा विफला तेन दृष्टं पदाम्बुजम् सर्वेषां वाञ्छितं मातर्गोलोके भारते धुना सर्वादेव्य प्रकृत्यंशा जन्या प्राकृतिका ध्रुवम् त्वं कृष्णाङ्गार्धसम्भूता तुल्या कृष्णेन सर्वतः श्रीकृष्णस्त्वमयं राधा त्वं राधा वा हरि स्वयं न हि वेदेषु मे दृष्ट इति केन निरूपितम् ब्रह्माण्डात् बहिरूर्ध्वं च गोलोकोऽस्ति यथाम्बिके वैकुण्ठश्चाप्यजन्यश्च त्वमजन्यतताम्बिके यथा समस्तब्रह्माण्डे श्रीकृष्णांशांश जीविनः तथा शक्ति स्वरूपा त्वं तेषु सर्वेषु संस्थिता पुरुषाश्च हरिरंशास्त्वदंशा निखिला स्त्रियः आत्मना देहरूपा त्वं मत्स्याधारस्त्वमेव हि अस्यानो प्राणैस्त्वं मातस्त्वत्प्राणैरयमीश्वरः किमहो निर्मितकेन हेतुना शिल्पकरिणा
नित्योऽयं च तथा कृष्णस्त्वं च नित्या तथाम्बिके अस्यां शात्वं त्वदंशो वाप्ययं केन निरूपितः अहं विधाता जगतां देवानां जनक स्वयं संपटित्वा गुरुमुखाद् भवन्त्येव बुधा जनाः गुणानां वास्तवानां ते शतांशं वक्तुमक्षमः वेदो वा पंडितो वान्यः को वा त्वां स्तोतुमीश्वरः सवानां जनकं ज्ञानं बुद्धिर्ज्ञानाम्बिका सदा त्वं बुद्धिर्जननी मातः को वा त्वां स्तोतुमीश्वरः यद्वस्तु दृष्टं सर्वेषां तद्धि वक्तुं बुधक्षमः यदद्दृष्टा श्रुते वस्तु तन्निर्वक्तुं च कक्षमः अहं महेशो अनन्तश्च स्तोतुं त्वां कोऽपि न क्षमः सरस्वती च वेदाश्च क्षमः कस्तोतुमीश्वरः यथा गमं यथोक्तं च न मां निन्दितुमर्हसि ईश्वराणामीश्वरस्य योग्या योग्ये समकृपा जनस्य प्रतिपाल्यस्य क्षणे दोषक्षणे गुणः जननी जनको यो वा सर्वं क्षमति स्नेहतः इत्युक्त्वा जगतां धाता तस्तौ च पुरतस्तयोः प्रणम्य चरणां भोजे सर्वेषां वन्द्यमीप्सितम् ब्रह्मणा च कृतं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः राधा माधवयोपाधे भक्तिर्दास्यं लभे ध्रुवम् कर्मण्यर्मूलनं कृत्वा मृत्युं जित्वा सुदुर्जयम् विलङ्घ्य सर्वलोकांश्च याति गोलोकमुत्तमम् श्रीनारायण उवाच ब्रह्मणस्तवनं श्रुत्वा तमोवाचः राधिका परं वृणो विधातस्त्वं यत्ते मनसि वर्तते राधिका वचनं श्रुत्वा तामुवाच जगत्विदिः वरं च युवयोपाद पद्मभक्तिं च देहि मे इत्युक्ते विधिना राधा तोर्णमोमित्युवाचः पुनर्ननाम तां भक्त्या विधाता जगतां पतिः तदा ब्रह्मा तयोर्मध्ये प्रज्वाल्य च हुताशनम् हरिं संस्मृत्य हवनं चकार विधिना विधिः उत्ताय शयनात् कृष्ण उवास वह्निसन्निधौ ब्रह्मणोक्तेन विधिना चकार हवनं स्वयं प्रणमय पुनः कृष्णं राधां तां जनकस्वयम् कौतुकं कारयामास सप्तधा च प्रदक्षिणां पुनः प्रदक्षिणां राधां कारयित्वा हुताशनम् प्रणमय ततः कृष्णं वासयामास तं विधिः तस्या हस्तं च श्रीकृष्णं ग्राहयामास तं विधिः
वेदोक्त सप्त मन्त्रांश्च पाठयामास माधवम् संस्थाप्य राधिका हस्तम् हरेर्वक्षसि वेदवेत् श्रीकृष्णहस्तम् राधायाः पृष्ठदेशे प्रजापतिः स्थापयामास मन्त्रां स्त्रीं पाठयामास राधिकाम् पारिजात प्रसूनानां मालां जानो विलम्बिताम् श्रीकृष्णस्य गले ब्रह्मा राधा द्वारा ददौ मुदा प्रणमय्य पुनःकृष्णं राधां च कमलोद्भवः राधा गले हरिद्वारा ददौ माला मनोहराम् पुनश्च वासयामास श्रीकृष्णं कमलोद्भवः तद्वामपार्श्वे राधां च सस्मितां कृष्णचेतसं पुटाञ्जलिं कारयित्वा माधवं राधिकां विधिः पाठयामास वेदोक्तान् पञ्चमन्त्रांश्च नारद प्रणामय्य पुनःकृष्णं समर्प्य राधिकां विधिः कन्यकां च यथा तातो भक्त्या तस्थो हरे पुरः एतस्मिन्नन्तरे देवाः सानन्दपुलकोद्गमाः दन्दबिम्बादयामासश्चानकं मुरजादिकम् पारिजात प्रसूनानां पुष्पवृष्टिर्बभूवः जगुर्गन्धर्व प्रवरा नृतुश्चप्सरोगणाः तुष्टव श्रीहरिं ब्रह्मा समोवाचः सस्मितः युवयोश्चरणाम्भोजे भक्तिं मे देहि दक्षिणां ब्रह्मणो वचनं श्रुत्वा समोवाच हरि स्वयं मदीयश्चरणाम्भोजे सुदृढभक्तेरस्तु ते स्वस्थानं गच्छ भद्रं ते भविता नात्र संशयः मया नियोजितं कर्म कुरुवत्स ममज्ञया श्रीकृष्णस्य वच श्रुत्वा विधाता जगतां मुनि प्रणम्य राधां कृष्णं च जगाम स्वालयं मुदा गते ब्रह्मणे सा देवी सस्मिता वक्रचक्षुषा साददर्श हरेर्वक्त्रं चच्चादव्रीडया मुखं पुलकाङ्कित सर्वाङ्गे कामवान प्रपीडिता प्रणम्य श्रीहरिं भक्त्या जगाम शयनं हरेः चन्दना गुरो पङ्कं च कस्तूरी कुङ्कुमान्वितम् ललाटे तिलकं कृत्वा ददौ कृष्णस्य वक्षसि ललाटे तिलकं कृत्वा ददौ कृष्णस्य वक्षसि सुधापूर्णं रत्नपात्रं मधुपूर्णं मनोहरं प्रददौ हरये भक्त्या प्रददौ हरये भक्त्या भुभुजे जगद्धीपतिः ताम्बूलं च वरं रम्यं कर्पूरादिसुवासितम् ददौ कृष्णाय साराधा सादरं भुभुजे हरिः च
सखादस्मित राधा हरे दत्तम सुधारसम तांबूलम तेन दत्तम च बुभुजे पुरतो हरे कृष्णश्चर्वित तांबूलम हदिकायै मुदा ददौ चकाद परया भक्त्या पपौ तन्मुख पंकजम् राधा चर्वित तांबूलम् ययाचे मधुसूदनः जहास न ददौ राधा क्षमेत्युक्तं तया मुदा चंदन गुरु कस्तूरी कुंकुम द्रवमुत्तमम् अधिकायाश्च सर्वांगे प्रददो माधव स्वयं यकामो ध्यायते नित्यं यस्यैक चरणाम्बुजं बभूवतस्य सवशो हदा संतोष कारणात् यद्भृत्य भृत्यैर्मदनो जित सर्वक्षणं मुने स्वेच्छामयो हि भगवान् हितस्तेन कुतूहलात् करे धृत्वा च तां कृष्णः स्थापयामास वक्षसि चकार शिथिलं वस्त्रं चुम्बनं च चतुर्विधम् बभूवरति युद्धेन विच्छिन्ना क्षुद्र घंटिका चुंबनेनोष्टरागश्च याश्लेषेण च पत्रकम् शृंगारेणैव कबरी सिन्दूरतिलकं मुने जगामालक्त कांकश्च विपरीतादिकेन च पुलकांकित सर्वांगे बभूव नव संगमात् मूर्च्छामवापस राधा बुभुदेन दिवानिशम् प्रत्यंगेनैव प्रत्यंगमंगेनांगं समाश्लिषम् प्रत्यंगेनैव प्रत्यंगम् अंगेनांगं समाश्लिषत् शृंगाराष्टविधं कृष्णश्चकारकामशास्त्रवेत् पुनस्तां च समाश्लिष्य सस्मितां वक्रलोचनां शतविक्षत सर्वांगीं नखदन्तैश्चकारः कंकणानां किंकिणीनां मञ्जीराणां मनोहरः बभूव शब्दस्तत्रैव शृंगारस मनोद्भवः बभूव शब्दस्तत्रैव शृंगारस मरोद्भवः पुनस्तां च समाकृष्य शय्यायां च निवेश्य च चकाररहितां राधां कबरे बन्धवाससा निर्जने कौतुकाकृष्णः कामशास्त्रविशारदः चूडावेशां शोकैर्हीनं चकारतं च राधिका न कस्य कस्माद्धानिश्च तौ द्वौ कार्यविशारदौ जग्राहराधाहस्तप्तो माधवो रत्नदर्पणम् मुरली माधवकरा जग्राहराधिका बलात् चित्तापहारं राधायाश्चकार माधवो बलात् जहार राधिकारासान् माधवस्यापि मानसं निवृत्ते कामयुद्धे च सस्मिता वक्रलोचना
प्रददो मुरलीं प्रीत्या श्रीकृष्णाय महात्मने प्रददो दर्पणं कृष्णः क्रीडाकमलमुज्ज्वलम् चकार कबरीं रम्यां सिन्दूरतिलकं ददो विचित्रपत्रकं वेषं चकारैवं विधं हरिः विश्वकर्मा न जानाति सकीनामपि काकथा वेषं विधातुं कृष्णस्य यदा राधा समुद्यता बभूव शिशुरूपं च कैशोरं च विहाय च ददर्श बालरूपं तं रुदन्तं पीडितं क्षुधा यादृशं प्रददौ नन्दो भीतं तादृशमच्युतं विनिश्वस्य च सरधा हृदयेन विधूयता इतस्ततस्तं पश्यन्ति शोकार्ता विरहातुरा उवाच कृष्णमुद्दिश्य काकोक्तिमिति कातरा मायां करोषि मायेश किङ्करीं कथमीदृशीम् इत्येवमुक्त्वा सराधा पपात च रुरोद च रुरोद कृष्णस्तत्रैव वाग्बभुवा शरीरिणी कथं रोधिषिर्हदे त्वं स्मर कृष्णपदाम्बुजम् तारासमण्डलं यावन्नक्तमत्रागमिष्यति करिष्यसि रतिं नित्यं हरिणा सार्धमीप्सितां छायां विधाय स्वगृहे स्वयमागत्य मारुद कृत्वा क्रोडे च प्राणेशं मायेशं बालरूपिणम् त्यज शोकं गृहं गच्छ सुन्दरीत्थं प्रबोधिता श्रुत्वैवं वचनं राधा कृत्वा क्रोडे च बालकम् ददर्श पुष्पोद्यानं च वनं सद्रत्नमण्डपम् तूर्णं वृन्दावनाद्राधा जगामनन्दमन्दिरम् सामानो यायिनी देवी निमेषार्धेन नारद संसिक्तस्निग्धमधुररसनारक्तलोचना यशोदायै शिशुं दातुम् उद्युता सत्युवाचः गृहीत्वैवं शिशुं स्थूलं रुदन्तं च क्षुधातुरम् गोष्ठे त्वत्स्वामिना दत्तं प्राप्नोमि यतनां पति संसिक्तं वसनं वत्से मेघाचन्नेति दुर्दिने पिच्चिले कर्दमोद्रेके यशोदा ऊढुमक्षमा गृहाण बालकं भद्रे स्तनं दत्त्वा प्रबोधय गृहं चिरं परित्यक्तं यामि तिष्ठ सुखं सती इत्युक्त्वा बालकं दत्त्वा जगाम स्वगृहं प्रति यशोदा बालकं नीत्वा चुचुम्ब च स्तनं ददो बहिर्निविष्टा सा राधा स्वगृहे गृहकर्मणि नित्यं नक्तं रतिं तत्र चकार हरिणा सह इत्येवं कथितं वत्स श्रीकृष्णचरितं शुभम् सुखदं मोक्षदं पुण्यम् अपारं कथयामि ते इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे
नारायण नारद संवादे राधा कृष्ण विवाह नव संगम प्रस्तावो नाम पंचदशोध्यायः।